श्रीगणेशाय नमः। अथ श्री त्रिपुरसुन्दरी स्तोत्रम्। श्वेतपद्मासनारूढां शुद्धस्फटिकसन्निभां वन्दे वाग्देवतां ध्यात्वा देवीं त्रिपुरसुन्दरीं शैलाधिराजतनयां शङ्करप्रियवल्लभां तरुणेन्दुनिभां वन्दे देवीं त्रिपुरसुन्दरीं सर्वभूतमनोरम्यां सर्वभूतेषु संस्थितां सर्वसम्पत्करीं वन्दे देवीं त्रिपुरसुन्दरी। पद्मालयां पद्महस्तां पद्मसम्भवसेवितां पद्मरागनिभां वन्दे देवीं त्रिपुरसुन्दरीं पञ्चबाणधनुर्बाण पाशाङ्कुशधरां शुभां पञ्चब्रह्ममयीं वन्दे देवीं त्रिपुरसुन्दरीं। षट्पुण्डरीकनिलयां षडाननसुतामिमां षट्कोणान्तःस्थितां वन्दे देवीं त्रिपुरसुन्दरीं। हरार्धभागनिलयाम् अम्बाम् अद्रिसुतां मृडां हरिप्रियानुजां वन्दे देवीं त्रिपुरसुन्दरीं। अष्टैश्वर्यप्रदाम् अम्बाम् अष्टदिक्पालसेविताम् अष्टमूर्तिमयीं वन्दे देवीं त्रिपुरसुन्दरीं। नवमाणिक्यमकुटां नवनाथसुपूजितां नवयौवनशोभाढ्यां वन्दे त्रिपुरसुन्दरीं। काञ्चीवासमनोरम्यां काञ्चीदामविभूषितां काञ्चीपुरीश्वरीं वन्दे देवीं त्रिपुरसुन्दरीम्। अथ श्री त्रिपुरसुन्दरी कवचम्। ॐ कहकारः पातु शीर्षे मे, एकारः पातु फालके, ईकारः पातु वक्त्रं मे, लकारः कूर्पयुग्मके, ह्रींकारः पातु हृदयं, वाग्भवश्च सदावतु, हकारः पातु जठरं, सकारो नाभिदेशके, ककारः पार्श्वभागे च, हकारः पातु पृष्ठके, लकारश्च नितम्बे मे, ह्रींकारः पातु मूलके, कामराजः सदा पातु जठरादिप्रदेशके, सकारः पातु कट्यां मे, ककारः पातु लिङ्गके, लकारो जानुनी पातु, ह्रींकारो जङ्घयुग्मके, शक्तिबीजं सदा पातु, मूलविद्या सदावतु, त्रिपुरा मां सदा पातु, त्रिपुरेशी च सर्वदा, त्रिपुरा सुन्दरी पातु, वसुपत्रस्य देवता, त्रिपुरावासिनी पातु, त्रिपुरा श्रीः सदावतु, त्रिपुरा मालिनी पातु, त्रिपुरा सिद्धिदावतु, त्रिपुरा तथा पातु, पातु त्रिपुरा भैरवी, अणिमाद्यास्तथा पान्तु, ब्राह्मह्याद्याः पान्तु मां सदा, नवमुद्रास्तथा पान्तु, कामाकर्षणि पूर्विकाः पान्तु मां षोडशारे तु अनङ्गकुसुमादिकाः पान्तु मामष्टपत्रेषु सर्वसंक्षोभणादिकाः पान्तु चक्रकोणेषु सर्वसिद्धिप्रदायिकाः पान्तु मां बाह्यकोणेषु मध्यादिकोणके तथा सर्वज्ञाद्यास्तथा पान्तु सर्वाभीष्टप्रपूरिकाः वशिन्याद्यास्तथा पान्तु वसुपत्रस्य देवताः त्रिकोणस्यान्तरालेषु पान्तु मामायुधानि च कामेश्वर्यादिकाः पान्तु त्रिकोणे कोणसंस्थिताः विन्दुचक्रे तथा पातु श्रीमत्त्रिपुरसुन्दरी। इदं श्रीकवचं नित्यं त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिमवाप्नोति सर्वाभीष्टफलप्रदं। श्रीत्रिपुरसुन्दरी देव्यार्पणमस्तु। श्वेतपद्मासनारूढां शुद्धस्फटिकसन्निभां वन्दे वाग्देवतां ध्यात्वा देवीं त्रिपुरसुन्दरीं शैलाधिराजतनयां शङ्करप्रियवल्लभां तरुणेन्दुनिभां वन्दे देवीं त्रिपुरसुन्दरीं सर्वभूतमनोरम्यां सर्वभूतेषु संस्थितां सर्वसम्पत्करीं वन्दे देवीं त्रिपुरसुन्दरी। पद्मालयां पद्महस्तां पद्मसम्भवसेवितां पद्मरागनिभां वन्दे देवीं त्रिपुरसुन्दरीं। पञ्चबाणधनुर्बाण पाशाङ्कुशधरां शुभां पञ्चब्रह्ममयीं वन्दे देवीं त्रिपुरसुन्दरीं। षट्पुण्डरीकनिलयां षडाननसुतामिमां षट्कोणान्तःस्थितां वन्दे देवीं त्रिपुरसुन्दरीं। हरार्धभागनिलयां अम्बाम् अद्रिसुतां मृडां हरिप्रियानुजां वन्दे देवीं त्रिपुरसुन्दरीं। अष्टैश्वर्यप्रदाम् अम्बाम् अष्टदिक्पालसेविताम् अष्टमूर्तिमयीं वन्दे देवीं त्रिपुरसुन्दरीं। नवमाणिक्यमकुटां नवनाथसुपूजितां नवयौवनशोभाढ्यां वन्दे त्रिपुरसुन्दरीं। काञ्चीवासमनोरम्यां काञ्चीदामविभूषितां काञ्चीपुरीश्वरीं वन्दे देवीं त्रिपुरसुन्दरीम्। अथ श्री त्रिपुरसुन्दरी कवचम्। ॐ कहकारः पातु शीर्षे मे, एकारः पातु फालके, ईकारः पातु वक्त्रं मे, लकारः कूर्पयुग्मके, ह्रींकारः पातु हृदयं, वाग्भवश्च सदावतु, हकारः पातु जठरं, सकारो नाभिदेशके, कौकारः पार्श्वभागे च, हकारः पातु पृष्ठके, लकारश्च नितम्बे मे, ह्रींकारः पातु मूलके, कामराजः सदा पातु जठरादिप्रदेशके, सौकारः पातु कट्यां मे, कौकारः पातु लिङ्गके, लौकारो जानुनी पातु, ह्रींकारो जङ्घयुग्मके, शक्तिबीजं सदा पातु, मूलविद्या सदावतु, त्रिपुरा मां सदा पातु, त्रिपुरेशी च सर्वदा, त्रिपुरा सुन्दरी पातु, वसुपत्रस्य देवता, त्रिपुरावासिनी पातु, त्रिपुरा श्रीः सदावतु, त्रिपुरा मालिनी पातु, त्रिपुरा सिद्धिदावतु, त्रिपुरा तथा पातु, पातु त्रिपुरा भैरवी, अणिमाद्यास्तथा पान्तु, ब्राह्मह्याद्याः पान्तु मां सदा, नवमुद्रास्तथा पान्तु, कामाकर्षणि पूर्विकाः पान्तु मां षोडशारे तु अनङ्गकुसुमादिकाः पान्तु मामष्टपत्रेषु सर्वसंक्षोभणादिकाः पान्तु चक्रकोणेषु सर्वसिद्धिप्रदायिकाः पान्तु मां बाह्यकोणेषु मध्यादिकोणके तथा सर्वज्ञाद्यास्तथा पान्तु सर्वाभीष्टप्रपूरिकाः वशिन्याद्यास्तथा पान्तु वसुपत्रस्य देवताः त्रिकोणस्यान्तरालेषु पान्तु मामायुधानि च कामेश्वर्यादिकाः पान्तु त्रिकोणे कोणसंस्थिताः विन्दुचक्रे तथा पातु श्रीमत्त्रिपुरसुन्दरी। इदं श्रीकवचं नित्यं त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिमवाप्नोति सर्वाभीष्टफलप्रदं। श्रीत्रिपुरसुन्दरी देव्यार्पणमस्तु। श्वेतपद्मासनारूढां शुद्धस्फटिकसन्निभां वन्दे वाग्देवतां ध्यात्वा देवीं त्रिपुरसुन्दरीं शैलाधिराजतनयां शङ्करप्रियवल्लभां तरुणेन्दुनिभां वन्दे देवीं त्रिपुरसुन्दरीं सर्वभूतमनोरम्यां सर्वभूतेषु संस्थितां सर्वसम्पत्करीं वन्दे देवीं त्रिपुरसुन्दरी। पद्मालयां पद्महस्तां पद्मसम्भवसेवितां पद्मरागनिभां वन्दे देवीं त्रिपुरसुन्दरीं पञ्चबाणधनुर्बाण पाशाङ्कुशधरां शुभां पञ्चब्रह्ममयीं वन्दे देवीं त्रिपुरसुन्दरीं। षट्पुण्डरीकनिलयां षडाननसुतामिमां षट्कोणान्तःस्थितां वन्दे देवीं त्रिपुरसुन्दरीं। हरार्धभागनिलयाम् अम्बाम् अद्रिसुतां मृडां हरिप्रियानुजां वन्दे देवीं त्रिपुरसुन्दरीं। अष्टैश्वर्यप्रदाम् अम्बाम् अष्टदिक्पालसेविताम् अष्टमूर्तिमयीं वन्दे देवीं त्रिपुरसुन्दरीं। नवमाणिक्यमकुटां नवनाथसुपूजितां नवयौवनशोभाढ्यां वन्दे त्रिपुरसुन्दरीं। काञ्चीवासमनोरम्यां काञ्चीदामविभूषितां काञ्चीपुरीश्वरीं वन्दे देवीं त्रिपुरसुन्दरीम्। अथ श्री त्रिपुरसुन्दरी कवचम्। ॐ कहकारः पातु शीर्षे मे, एकारः पातु फालके, ईकारः पातु वक्त्रं मे, लकारः कूर्पयुग्मके, ह्रींकारः पातु हृदयं, वाग्भवश्च सदावतु, हकारः पातु जठरं, सकारो नाभिदेशके, ककारः पार्श्वभागे च, हकारः पातु पृष्ठके, लकारश्च नितम्बे मे, ह्रींकारः पातु मूलके, कामराजः सदा पातु जठरादिप्रदेशके, सकारः पातु कट्यां मे, कौकारः पातु लिङ्गके, लकारो जानुनी पातु, ह्रींकारो जङ्घयुग्मके, शक्तिबीजं सदा पातु, मूलविद्या सदावतु, त्रिपुरा मां सदा पातु, त्रिपुरेशी च सर्वदा, त्रिपुरा सुन्दरी पातु, वसुपत्रस्य देवता, त्रिपुरावासिनी पातु, त्रिपुरा श्रीः सदावतु, त्रिपुरा मालिनी पातु, त्रिपुरा सिद्धिदावतु, त्रिपुरा तथा पातु, पातु त्रिपुरा भैरवी, अणिमाद्यास्तथा पान्तु, ब्राह्मह्याद्याः पान्तु मां सदा, नवमुद्रास्तथा पान्तु, कामाकर्षणि पूर्विकाः पान्तु मां षोडशारे तु अनङ्गकुसुमादिकाः पान्तु मामष्टपत्रेषु सर्वसंक्षोभणादिकाः पान्तु चक्रकोणेषु सर्वसिद्धिप्रदायिकाः पान्तु मां बाह्यकोणेषु मध्यादिकोणके तथा सर्वज्ञाद्यास्तथा पान्तु सर्वाभीष्टप्रपूरिकाः वशिन्याद्यास्तथा पान्तु वसुपत्रस्य देवताः त्रिकोणस्यान्तरालेषु पान्तु मामायुधानि च कामेश्वर्यादिकाः पान्तु त्रिकोणे कोणसंस्थिताः विन्दुचक्रे तथा पातु श्रीमत्त्रिपुरसुन्दरी। इदं श्रीकवचं नित्यं त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिमवाप्नोति सर्वाभीष्टफलप्रदं। श्रीत्रिपुरसुन्दरी देव्यार्पणमस्तु। श्वेतपद्मासनारूढां शुद्धस्फटिकसन्निभां वन्दे वाग्देवतां ध्यात्वा देवीं त्रिपुरसुन्दरीं शैलाधिराजतनयां शङ्करप्रियवल्लभां। तरुणेन्दुनिभां वन्दे देवीं त्रिपुरसुन्दरीं सर्वभूतमनोरम्यां सर्वभूतेषु संस्थितां सर्वसम्पत्करीं वन्दे देवीं त्रिपुरसुन्दरी। पद्मालयां पद्महस्तां पद्मसम्भवसेवितां पद्मरागनिभां वन्दे देवीं त्रिपुरसुन्दरीं। पञ्चबाणधनुर्बाण पाशाङ्कुशधरां शुभां पञ्चब्रह्ममयीं वन्दे देवीं त्रिपुरसुन्दरीं। षट्पुण्डरीकनिलयां षडाननसुतामिमां षट्कोणान्तःस्थितां वन्दे देवीं त्रिपुरसुन्दरीं। हरार्धभागनिलयाम् अम्बाम् अद्रिसुतां मृडां हरिप्रियानुजां वन्दे देवीं त्रिपुरसुन्दरीं। अष्टैश्वर्यप्रदाम् अम्बाम् अष्टदिक्पालसेविताम् अष्टमूर्तिमयीं वन्दे देवीं त्रिपुरसुन्दरीं। नवमाणिक्यमकुटां नवनाथसुपूजितां नवयौवनशोभाढ्यां वन्दे त्रिपुरसुन्दरीं। काञ्चीवासमनोरम्यां काञ्चीदामविभूषितां काञ्चीपुरीश्वरीं वन्दे देवीं त्रिपुरसुन्दरीम्। अथ श्री त्रिपुरसुन्दरी कवचम्। ॐ कहकारः पातु शीर्षे मे, एकारः पातु फालके, ईकारः पातु वक्त्रं मे, लकारः कूर्पयुग्मके, ह्रींकारः पातु हृदयं, वाग्भवश्च सदावतु, हकारः पातु जठरं, सकारो नाभिदेशके, ककारः पार्श्वभागे च, हकारः पातु पृष्ठके, लकारश्च नितम्बे मे, ह्रींकारः पातु मूलके, कामराजः सदा पातु जठरादिप्रदेशके, सकारः पातु कट्यां मे, ककारः पातु लिङ्गके, लकारो जानुनी पातु, ह्रींकारो जङ्घयुग्मके, शक्तिबीजं सदा पातु, मूलविद्या सदावतु, त्रिपुरा मां सदा पातु, त्रिपुरेशी च सर्वदा, त्रिपुरा सुन्दरी पातु, वसुपत्रस्य देवता, त्रिपुरावासिनी पातु, त्रिपुरा श्रीः सदावतु, त्रिपुरा मालिनी पातु, त्रिपुरा सिद्धिदावतु, त्रिपुरा तथा पातु, पातु त्रिपुरा भैरवी, अणिमाद्यास्तथा पान्तु, ब्रह्मह्याद्याः पान्तु मां सदा, नवमुद्रास्तथा पान्तु, कामाकर्षणि पूर्विकाः पान्तु मां षोडशारे तु अनङ्गकुसुमादिकाः पान्तु मामष्टपत्रेषु सर्वसंक्षोभणादिकाः पान्तु चक्रकोणेषु सर्वसिद्धिप्रदायिकाः पान्तु मां बाह्यकोणेषु मध्यादिकोणके तथा सर्वज्ञाद्यास्तथा पान्तु सर्वाभीष्टप्रपूरिकाः वशिन्याद्यास्तथा पान्तु वसुपत्रस्य देवताः त्रिकोणस्यान्तरालेषु पान्तु मामायुधानि च कामेश्वर्यादिकाः पान्तु त्रिकोणे कोणसंस्थिताः विन्दुचक्रे तथा पातु श्रीमत्त्रिपुरसुन्दरी। इदं श्रीकवचं नित्यं त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिमवाप्नोति सर्वाभीष्टफलप्रदं। श्रीत्रिपुरसुन्दरी देव्यार्पणमस्तु। श्वेतपद्मासनारूढां शुद्धस्फटिकसन्निभां वन्दे वाग्देवतां ध्यात्वा देवीं त्रिपुरसुन्दरीं शैलाधिराजतनयां शङ्करप्रियवल्लभां तरुणेन्दुनिभां वन्दे देवीं त्रिपुरसुन्दरीं सर्वभूतमनोरम्यां सर्वभूतेषु संस्थितां सर्वसम्पत्करीं वन्दे देवीं त्रिपुरसुन्दरी। पद्मालयां पद्महस्तां पद्मसम्भवसेवितां पद्मरागनिभां वन्दे देवीं त्रिपुरसुन्दरीं। पञ्चबाणधनुर्बाणो पाशाङ्कुशधरां शुभां पञ्चब्रह्ममयीं वन्दे देवीं त्रिपुरसुन्दरीं। षट्पुण्डरीकनिलयां षडाननसुतामिमां षट्कोणान्तःस्थितां वन्दे देवीं त्रिपुरसुन्दरीं। हरार्धभागनिलयाम् अम्बाम् अद्रिसुतां मृडां हरिप्रियानुजां वन्दे देवीं त्रिपुरसुन्दरीं। अष्टैश्वर्यप्रदाम् अम्बाम् अष्टदिक्पालसेविताम् अष्टमूर्तिमयीं वन्दे देवीं त्रिपुरसुन्दरीं। नवमाणिक्यमकुटां नवनाथसुपूजितां नवयौवनशोभाढ्यां वन्दे त्रिपुरसुन्दरीं। काञ्चीवासमनोरम्यां काञ्चीदामविभूषितां काञ्चीपुरीश्वरीं वन्दे देवीं त्रिपुरसुन्दरीम्। अथ श्री त्रिपुरसुन्दरी कवचम्। ॐ कहकारः पातु शीर्षे मे, एकारः पातु फालके, ईकारः पातु वक्त्रं मे, लकारः कूर्पयुग्मके, ह्रींकारः पातु हृदयं, वाग्भवश्च सदावतु, हकारः पातु जठरं, सकारो नाभिदेशके, कौकारः पार्श्वभागे च, हकारः पातु पृष्ठके, लकारश्च नितम्बे मे, ह्रींकारः पातु मूलके, कामराजः सदा पातु जठरादिप्रदेशके, सौकारः पातु कट्यां मे, कौकारः पातु लिङ्गके, लौकारो जानुनी पातु, ह्रींकारो जङ्घयुग्मके, शक्तिबीजं सदा पातु, मूलविद्या सदावतु, त्रिपुरा मां सदा पातु, त्रिपुरेशी च सर्वदा, त्रिपुरा सुन्दरी पातु, वसुपत्रस्य देवता, त्रिपुरावासिनी पातु, त्रिपुरा श्रीः सदावतु, त्रिपुरा मालिनी पातु, त्रिपुरा सिद्धिदावतु, त्रिपुरा तथा पातु, पातु त्रिपुरा भैरवी, अणिमाद्यास्तथा पान्तु, ब्राह्मह्याद्याः पान्तु मां सदा, नवमुद्रास्तथा पान्तु, कामाकर्षणि पूर्विकाः पान्तु मां षोडशारे तु अनङ्गकुसुमादिकाः पान्तु मामष्टपत्रेषु सर्वसंक्षोभणादिकाः पान्तु चक्रकोणेषु सर्वसिद्धिप्रदायिकाः पान्तु मां बाह्यकोणेषु मध्यादिकोणके तथा सर्वज्ञाद्यास्तथा पान्तु सर्वाभीष्टप्रपूरिकाः वशिन्याद्यास्तथा पान्तु वसुपत्रस्य देवताः त्रिकोणस्यान्तरालेषु पान्तु मामायुधानि च कामेश्वर्यादिकाः पान्तु त्रिकोणे कोणसंस्थिताः विन्दुचक्रे तथा पातु श्रीमत्त्रिपुरसुन्दरी। इदं श्रीकवचं नित्यं त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिमवाप्नोति सर्वाभीष्टफलप्रदं। श्रीत्रिपुरसुन्दरी देव्यार्पणमस्तु। श्वेतपद्मासनारूढां शुद्धस्फटिकसन्निभां वन्दे वाग्देवतां ध्यात्वा देवीं त्रिपुरसुन्दरीं शैलाधिराजतनयां शङ्करप्रियवल्लभां तरुणेन्दुनिभां वन्दे देवीं त्रिपुरसुन्दरीं सर्वभूतमनोरम्यां सर्वभूतेषु संस्थितां सर्वसम्पत्करीं वन्दे देवीं त्रिपुरसुन्दरी। पद्मालयां पद्महस्तां पद्मसम्भवसेवितां पद्मरागनिभां वन्दे देवीं त्रिपुरसुन्दरीं। पञ्चबाणधनुर्बाण पाशाङ्कुशधरां शुभां पञ्चब्रह्ममयीं वन्दे देवीं त्रिपुरसुन्दरीं। षट्पुण्डरीकनिलयां षडाननसुतामिमां षट्कोणान्तःस्थितां वन्दे देवीं त्रिपुरसुन्दरीं। हरार्धभागनिलयाम् अम्बाम् अद्रिसुतां मृडां हरिप्रियानुजां वन्दे देवीं त्रिपुरसुन्दरीं। अष्टैश्वर्यप्रदाम् अम्बाम् अष्टदिक्पालसेविताम् अष्टमूर्तिमयीं वन्दे देवीं त्रिपुरसुन्दरीं। नवमाणिक्यमकुटां नवनाथसुपूजितां नवयौवनशोभाढ्यां वन्दे त्रिपुरसुन्दरीं। काञ्चीवासमनोरम्यां काञ्चीदामविभूषितां काञ्चीपुरीश्वरीं वन्दे देवीं त्रिपुरसुन्दरीम्। अथ श्री त्रिपुरसुन्दरी कवचम्। ॐ कहकारः पातु शीर्षे मे, एकारः पातु फालके, ईकारः पातु वक्त्रं मे, लकारः कूर्पयुग्मके, ह्रींकारः पातु हृदयं, वाग्भवश्च सदावतु, हकारः पातु जठरं, सकारो नाभिदेशके, कौकारः पार्श्वभागे च, हकारः पातु पृष्ठके, लकारश्च नितम्बे मे, ह्रींकारः पातु मूलके, कामराजः सदा पातु जठरादिप्रदेशके, सौकारः पातु कट्यां मे, कौकारः पातु लिङ्गके, लौकारो जानुनी पातु, ह्रींकारो जङ्घयुग्मके, शक्तिबीजं सदा पातु, मूलविद्या सदावतु, त्रिपुरा मां सदा पातु, त्रिपुरेशी च सर्वदा, त्रिपुरा सुन्दरी पातु, वसुपत्रस्य देवता, त्रिपुरावासिनी पातु, त्रिपुरा श्रीः सदावतु, त्रिपुरा मालिनी पातु, त्रिपुरा सिद्धिदावतु, त्रिपुरा तथा पातु, पातु त्रिपुरा भैरवी, अणिमाद्यास्तथा पान्तु, ब्राह्मह्याद्याः पान्तु मां सदा, नवमुद्रास्तथा पान्तु, कामाकर्षणि पूर्विकाः पान्तु मां षोडशारे तु अनङ्गकुसुमादिकाः पान्तु मामष्टपत्रेषु सर्वसंक्षोभणादिकाः पान्तु चक्रकोणेषु सर्वसिद्धिप्रदायिकाः पान्तु मां बाह्यकोणेषु मध्यादिकोणके तथा सर्वज्ञाद्यास्तथा पान्तु सर्वाभीष्टप्रपूरिकाः वशिन्याद्यास्तथा पान्तु वसुपत्रस्य देवताः त्रिकोणस्यान्तरालेषु पान्तु मामायुधानि च कामेश्वर्यादिकाः पान्तु त्रिकोणे कोणसंस्थिताः विन्दुचक्रे तथा पातु श्रीमत्त्रिपुरसुन्दरी। इदं श्रीकवचं नित्यं त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिमवाप्नोति सर्वाभीष्टफलप्रदं। श्रीत्रिपुरसुन्दरी देव्यार्पणमस्तु। श्वेतपद्मासनारूढां शुद्धस्फटिकसन्निभां वन्दे वाग्देवतां ध्यात्वा देवीं त्रिपुरसुन्दरीं शैलाधिराजतनयां शङ्करप्रियवल्लभां तरुणेन्दुनिभां वन्दे देवीं त्रिपुरसुन्दरीं सर्वभूतमनोरम्यां सर्वभूतेषु संस्थितां सर्वसम्पत्करीं वन्दे देवीं त्रिपुरसुन्दरी। पद्मालयां पद्महस्तां पद्मसम्भवसेवितां पद्मरागनिभां वन्दे। देवीं त्रिपुरसुन्दरीं पञ्चबाणधनुर्बाण पाशाङ्कुशधरां शुभां पञ्चब्रह्ममयीं वन्दे देवीं त्रिपुरसुन्दरीं षट्पुण्डरीकनिलयां षडाननसुतामिमां षट्कोणान्तःस्थितां वन्दे देवीं त्रिपुरसुन्दरीं हरार्धभागनिलयाम् अम्बाम् अद्रिसुतां मृडां हरिप्रियानुजां वन्दे देवीं त्रिपुरसुन्दरीम् अष्टैश्वर्यप्रदाम् अम्बाम् अष्टदिक्पालसेविताम् अष्टमूर्तिमयीं वन्दे देवीं त्रिपुरसुन्दरीं नवमाणिक्यमकुटां नवनाथसुपूजितां नवयौवनशोभाढ्यां वन्दे त्रिपुरसुन्दरीं काञ्चीवासमनोरम्यां काञ्चीदामविभूषितां काञ्चीपुरीश्वरीं वन्दे देवीं त्रिपुरसुन्दरीम्। अथ श्री त्रिपुरसुन्दरी कवचम्। ॐ कहकारः पातु शीर्षे मे, एकारः पातु फालके, ईकारः पातु वक्त्रं मे, लकारः कूर्पयुग्मके, ह्रींकारः पातु हृदयं, वाग्भवश्च सदावतु, हकारः पातु जठरं, सकारो नाभिदेशके, कौकारः पार्श्वभागे च, हकारः पातु पृष्ठके, लकारश्च नितम्बे मे, ह्रींकारः पातु मूलके, कामराजः सदा पातु जठरादिप्रदेशके, सौकारः पातु कट्यां मे, कौकारः पातु लिङ्गके, लौकारो जानुनी पातु, ह्रींकारो जङ्घयुग्मके, शक्तिबीजं सदा पातु, मूलविद्या सदावतु, त्रिपुरा मां सदा पातु, त्रिपुरेशी च सर्वदा, त्रिपुरा सुन्दरी पातु, वसुपत्रस्य देवता, त्रिपुरावासिनी पातु, त्रिपुरा श्रीः सदावतु, त्रिपुरा मालिनी पातु, त्रिपुरा सिद्धिदावतु, त्रिपुरा तथा पातु, पातु त्रिपुरा भैरवी, अणिमाद्यास्तथा पान्तु, ब्राह्मह्याद्याः पान्तु मां सदा, नवमुद्रास्तथा पान्तु, कामाकर्षणि पूर्विकाः पान्तु मां षोडशारे तु अनङ्गकुसुमादिकाः पान्तु मामष्टपत्रेषु सर्वसंक्षोभणादिकाः पान्तु चक्रकोणेषु सर्वसिद्धिप्रदायिकाः पान्तु मां बाह्यकोणेषु मध्यादिकोणके तथा सर्वज्ञाद्यास्तथा पान्तु सर्वाभीष्टप्रपूरिकाः वशिन्याद्यास्तथा पान्तु वसुपत्रस्य देवताः त्रिकोणस्यान्तरालेषु पान्तु मामायुधानि च कामेश्वर्यादिकाः पान्तु त्रिकोणे कोणसंस्थिताः विन्दुचक्रे तथा पातु श्रीमत्त्रिपुरसुन्दरी। इदं श्रीकवचं नित्यं त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिमवाप्नोति सर्वाभीष्टफलप्रदं। श्रीत्रिपुरसुन्दरी देव्यार्पणमस्तु। श्वेतपद्मासनारूढां शुद्धस्फटिकसन्निभां वन्दे वाग्देवतां ध्यात्वा देवीं त्रिपुरसुन्दरीं शैलाधिराजतनयां शङ्करप्रियवल्लभां तरुणेन्दुनिभां वन्दे देवीं त्रिपुरसुन्दरीं सर्वभूतमनोरम्यां सर्वभूतेषु संस्थितां सर्वसम्पत्करीं वन्दे देवीं त्रिपुरसुन्दरी। पद्मालयां पद्महस्तां पद्मसम्भवसेवितां पद्मरागनिभां वन्दे देवीं त्रिपुरसुन्दरीं पञ्चबाणधनुर्बाण पाशाङ्कुशधरां शुभां। पञ्चब्रह्ममयीं वन्दे देवीं त्रिपुरसुन्दरीं। षट्पुण्डरीकनिलयां षडाननसुतामिमां षट्कोणान्तः स्थितां वन्दे देवीं त्रिपुरसुन्दरीं। हरार्धभागनिलयाम् अम्बाम् अद्रिसुतां मृडां हरिप्रियानुजां वन्दे देवीं त्रिपुरसुन्दरीं। अष्टैश्वर्यप्रदाम् अम्बाम् अष्टदिक्पालसेविताम् अष्टमूर्तिमयीं वन्दे देवीं त्रिपुरसुन्दरीं। नवमाणिक्यमकुटां नवनाथसुपूजितां नवयौवनशोभाढ्यां वन्दे त्रिपुरसुन्दरीं। काञ्चीवासमनोरम्यां काञ्चीदामविभूषितां काञ्चीपुरीश्वरीं वन्दे देवीं त्रिपुरसुन्दरीम्। अथ श्री त्रिपुरसुन्दरी कवचम्। ॐ कहकारः पातु शीर्षे मे, एकारः पातु फालके, ईकारः पातु वक्त्रं मे, लकारः कूर्पयुग्मके, ह्रींकारः पातु हृदयं, वाग्भवश्च सदावतु, हकारः पातु जठरं, सकारो नाभिदेशके, कौकारः पार्श्वभागे च, हकारः पातु पृष्ठके, लकारश्च नितम्बे मे, ह्रींकारः पातु मूलके, कामराजः सदा पातु जठरादिप्रदेशके, सौकारः पातु कट्यां मे, कौकारः पातु लिङ्गके, लौकारो जानुनी पातु, ह्रींकारो जङ्घयुग्मके, शक्तिबीजं सदा पातु, मूलविद्या सदावतु, त्रिपुरा मां सदा पातु, त्रिपुरेशी च सर्वदा, त्रिपुरा सुन्दरी पातु, वसुपत्रस्य देवता, त्रिपुरावासिनी पातु, त्रिपुरा श्रीः सदावतु, त्रिपुरा मालिनी पातु, त्रिपुरा सिद्धिदावतु, त्रिपुरा तथा पातु, पातु त्रिपुरा भैरवी, अणिमाद्यास्तथा पान्तु, ब्राह्मह्याद्याः पान्तु मां सदा, नवमुद्रास्तथा पान्तु, कामाकर्षणि पूर्विकाः पान्तु मां षोडशारे तु अनङ्गकुसुमादिकाः पान्तु मामष्टपत्रेषु सर्वसंक्षोभणादिकाः पान्तु चक्रकोणेषु सर्वसिद्धिप्रदायिकाः पान्तु मां बाह्यकोणेषु मध्यादिकोणके तथा सर्वज्ञाद्यास्तथा पान्तु सर्वाभीष्टप्रपूरिकाः वशिन्याद्यास्तथा पान्तु वसुपत्रस्य देवताः त्रिकोणस्यान्तरालेषु पान्तु मामायुधानि च कामेश्वर्यादिकाः पान्तु त्रिकोणे कोणसंस्थिताः विन्दुचक्रे तथा पातु श्रीमत्त्रिपुरसुन्दरी। इदं श्रीकवचं नित्यं त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिमवाप्नोति सर्वाभीष्टफलप्रदं। श्रीत्रिपुरसुन्दरी देव्यार्पणमस्तु। श्वेतपद्मासनारूढां शुद्धस्फटिकसन्निभां वन्दे वाग्देवतां ध्यात्वा देवीं त्रिपुरसुन्दरीं शैलाधिराजतनयां शङ्करप्रियवल्लभां तरुणेन्दुनिभां वन्दे देवीं त्रिपुरसुन्दरीं सर्वभूतमनोरम्यां सर्वभूतेषु संस्थितां सर्वसम्पत्करीं वन्दे देवीं त्रिपुरसुन्दरी। पद्मालयां पद्महस्तां पद्मसम्भवसेवितां पद्मरागनिभां वन्दे देवीं त्रिपुरसुन्दरीं पञ्चबाणधनुर्बाण पाशाङ्कुशधरां शुभां पञ्चब्रह्ममयीं वन्दे देवीं त्रिपुरसुन्दरीं। षट्पुण्डरीकनिलयां षडाननसुतामिमां षट्कोणान्तः स्थितां वन्दे देवीं त्रिपुरसुन्दरीं। हरार्धभागनिलयाम् अम्बाम् अद्रिसुतां मृडां हरिप्रियानुजां वन्दे देवीं त्रिपुरसुन्दरीम्। अष्टैश्वर्यप्रदाम् अम्बाम् अष्टदिक्पालसेविताम् अष्टमूर्तिमयीं वन्दे देवीं त्रिपुरसुन्दरीं। नवमाणिक्यमकुटां नवनाथसुपूजितां नवयौवनशोभाढ्यां वन्दे त्रिपुरसुन्दरीं। काञ्चीवासमनोरम्यां काञ्चीदामविभूषितां काञ्चीपुरीश्वरीं वन्दे देवीं त्रिपुरसुन्दरीम्। अथ श्री त्रिपुरसुन्दरी कवचम्। ॐ कहकारः पातु शीर्षे मे, एकारः पातु फालके, ईकारः पातु वक्त्रं मे, लकारः कूर्पयुग्मके, ह्रींकारः पातु हृदयं, वाग्भवश्च सदावतु, हकारः पातु जठरं, सकारो नाभिदेशके, कौकारः पार्श्वभागे च, हकारः पातु पृष्ठके, लकारश्च नितम्बे मे, ह्रींकारः पातु मूलके, कामराजः सदा पातु जठरादिप्रदेशके, सौकारः पातु कट्यां मे, कौकारः पातु लिङ्गके, लौकारो जानुनी पातु, ह्रींकारो जङ्घयुग्मके, शक्तिबीजं सदा पातु, मूलविद्या सदावतु, त्रिपुरा मां सदा पातु, त्रिपुरेशी च सर्वदा, त्रिपुरा सुन्दरी पातु, वसुपत्रस्य देवता, त्रिपुरावासिनी पातु, त्रिपुरा श्रीः सदावतु, त्रिपुरा मालिनी पातु, त्रिपुरा सिद्धिदावतु, त्रिपुरा तथा पातु, पातु त्रिपुरा भैरवी, अणिमाद्यास्तथा पान्तु, ब्रह्मह्याद्याः पान्तु मां सदा, नवमुद्रास्तथा पान्तु, कामाकर्षणि पूर्विकाः पान्तु मां षोडशारे तु अनङ्गकुसुमादिकाः पान्तु मामष्टपत्रेषु सर्वसंक्षोभणादिकाः पान्तु चक्रकोणेषु सर्वसिद्धिप्रदायिकाः पान्तु मां बाह्यकोणेषु मध्यादिकोणके तथा सर्वज्ञाद्यास्तथा पान्तु सर्वाभीष्टप्रपूरिकाः वशिन्याद्यास्तथा पान्तु वसुपत्रस्य देवताः त्रिकोणस्यान्तरालेषु पान्तु मामायुधानि च कामेश्वर्यादिकाः पान्तु त्रिकोणे कोणसंस्थिताः विन्दुचक्रे तथा पातु श्रीमत्त्रिपुरसुन्दरी। इदं श्रीकवचं नित्यं त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिमवाप्नोति सर्वाभीष्टफलप्रदं। श्रीत्रिपुरसुन्दरी देव्यार्पणमस्तु। श्वेतपद्मासनारूढां शुद्धस्फटिकसन्निभां वन्दे वाग्देवतां ध्यात्वा देवीं त्रिपुरसुन्दरीं शैलाधिराजतनयां शङ्करप्रियवल्लभां तरुणेन्दुनिभां वन्दे देवीं त्रिपुरसुन्दरीं सर्वभूतमनोरम्यां सर्वभूतेषु संस्थितां सर्वसम्पत्करीं वन्दे देवीं त्रिपुरसुन्दरी। पद्मालयां पद्महस्तां पद्मसम्भवसेवितां पद्मरागनिभां वन्दे देवीं त्रिपुरसुन्दरीं पञ्चबाणधनुर्बाण पाशाङ्कुशधरां शुभां पञ्चब्रह्ममयीं वन्दे देवीं त्रिपुरसुन्दरीं षट्पुण्डरीकनिलयां षडाननसुतामिमां षट्कोणान्तः स्थितां वन्दे देवीं त्रिपुरसुन्दरीं। हरार्धभागनिलयाम् अम्बाम् अद्रिसुतां मृडां हरिप्रियानुजां वन्दे देवीं त्रिपुरसुन्दरीम्। अष्टैश्वर्यप्रदाम् अम्बाम् अष्टदिक्पालसेविताम् अष्टमूर्तिमयीं वन्दे देवीं त्रिपुरसुन्दरीं। नवमाणिक्यमकुटां नवनाथसुपूजितां नवयौवनशोभाढ्यां वन्दे त्रिपुरसुन्दरीं। काञ्चीवासमनोरम्यां काञ्चीदामविभूषितां काञ्चीपुरीश्वरीं वन्दे देवीं त्रिपुरसुन्दरीम्। अथ श्री त्रिपुरसुन्दरी कवचम्। ॐ कहकारः पातु शीर्षे मे, एकारः पातु फालके, ईकारः पातु वक्त्रं मे, लकारः कूर्पयुग्मके, ह्रींकारः पातु हृदयं, वाग्भवश्च सदावतु, हकारः पातु जठरं, सकारो नाभिदेशके, कौकारः पार्श्वभागे च, हकारः पातु पृष्ठके, लकारश्च नितम्बे मे, ह्रींकारः पातु मूलके, कामराजः सदा पातु जठरादिप्रदेशके, सौकारः पातु कट्यां मे, कौकारः पातु लिङ्गके, लौकारो जानुनी पातु, ह्रींकारो जङ्घयुग्मके, शक्तिबीजं सदा पातु, मूलविद्या सदावतु, त्रिपुरा मां सदा पातु, त्रिपुरेशी च सर्वदा, त्रिपुरा सुन्दरी पातु, वसुपत्रस्य देवता, त्रिपुरावासिनी पातु, त्रिपुरा श्रीः सदावतु, त्रिपुरा मालिनी पातु, त्रिपुरा सिद्धिदावतु, त्रिपुरा तथा पातु, पातु त्रिपुरा भैरवी, अणिमाद्यास्तथा पान्तु, ब्रह्मह्याद्याः पान्तु मां सदा, नवमुद्रास्तथा पान्तु, कामाकर्षणि पूर्विकाः पान्तु मां षोडशारे तु अनङ्गकुसुमादिकाः पान्तु मामष्टपत्रेषु सर्वसंक्षोभणादिकाः पान्तु चक्रकोणेषु सर्वसिद्धिप्रदायिकाः पान्तु मां बाह्यकोणेषु मध्यादिकोणके तथा सर्वज्ञाद्यास्तथा पान्तु सर्वाभीष्टप्रपूरिकाः वशिन्याद्यास्तथा पान्तु वसुपत्रस्य देवताः त्रिकोणस्यान्तरालेषु पान्तु मामायुधानि च कामेश्वर्यादिकाः पान्तु त्रिकोणे कोणसंस्थिताः विन्दुचक्रे तथा पातु श्रीमत्त्रिपुरसुन्दरी। इदं श्रीकवचं नित्यं त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिमवाप्नोति सर्वाभीष्टफलप्रदं। श्रीत्रिपुरसुन्दरी देव्यार्पणमस्तु। श्वेतपद्मासनारूढां शुद्धस्फटिकसन्निभां वन्दे वाग्देवतां ध्यात्वा देवीं त्रिपुरसुन्दरीं शैलाधिराजतनयां शङ्करप्रियवल्लभां तरुणेन्दुनिभां वन्दे देवीं त्रिपुरसुन्दरीं सर्वभूतमनोरम्यां सर्वभूतेषु संस्थितां सर्वसम्पत्करीं वन्दे देवीं त्रिपुरसुन्दरी। पद्मालयां पद्महस्तां पद्मसम्भवसेवितां पद्मरागनिभां वन्दे देवीं त्रिपुरसुन्दरीं पञ्चबाणधनुर्बाण पाशाङ्कुशधरां शुभां पञ्चब्रह्ममयीं वन्दे देवीं त्रिपुरसुन्दरीं षट्पुण्डरीकनिलयां षडाननसुतामिमां षट्कोणान्तःस्थितां वन्दे देवीं त्रिपुरसुन्दरीं हरार्धभागनिलयाम् अम्बाम् अद्रिसुतां मृडां हरिप्रियानुजां वन्दे। देवीं त्रिपुरसुन्दरीम् अष्टैश्वर्यप्रदाम् अम्बाम् अष्टदिक्पालसेविताम् अष्टमूर्तिमयीं वन्दे देवीं त्रिपुरसुन्दरीं नवमाणिक्यमकुटां नवनाथसुपूजितां नवयौवनशोभाढ्यां वन्दे त्रिपुरसुन्दरीं काञ्चीवासमनोरम्यां काञ्चीदामविभूषितां काञ्चीपुरीश्वरीं वन्दे देवीं त्रिपुरसुन्दरीम्। अथ श्री त्रिपुरसुन्दरी कवचम्। ॐ कहकारः पातु शीर्षे मे, एकारः पातु फालके, ईकारः पातु वक्त्रं मे, लकारः कूर्पयुग्मके, ह्रींकारः पातु हृदयं, वाग्भवश्च सदावतु, हकारः पातु जठरं, सकारो नाभिदेशके, कौकारः पार्श्वभागे च, हकारः पातु पृष्ठके, लकारश्च नितम्बे मे, ह्रींकारः पातु मूलके, कामराजः सदा पातु जठरादिप्रदेशके, सौकारः पातु कट्यां मे, कौकारः पातु लिङ्गके, लौकारो जानुनी पातु, ह्रींकारो जङ्घयुग्मके, शक्तिबीजं सदा पातु, मूलविद्या सदावतु, त्रिपुरा मां सदा पातु, त्रिपुरेशी च सर्वदा, त्रिपुरा सुन्दरी पातु, वसुपत्रस्य देवता, त्रिपुरावासिनी पातु, त्रिपुरा श्रीः सदावतु, त्रिपुरा मालिनी पातु, त्रिपुरा सिद्धिदावतु, त्रिपुरा तथा पातु, पातु त्रिपुरा भैरवी, अणिमाद्यास्तथा पान्तु, ब्राह्मह्याद्याः पान्तु मां सदा, नवमुद्रास्तथा पान्तु, कामाकर्षणि पूर्विकाः पान्तु मां षोडशारे तु अनङ्गकुसुमादिकाः पान्तु मामष्टपत्रेषु सर्वसंक्षोभणादिकाः पान्तु चक्रकोणेषु सर्वसिद्धिप्रदायिकाः पान्तु मां बाह्यकोणेषु मध्यादिकोणके तथा सर्वज्ञाद्यास्तथा पान्तु सर्वाभीष्टप्रपूरिकाः वशिन्याद्यास्तथा पान्तु वसुपत्रस्य देवताः त्रिकोणस्यान्तरालेषु पान्तु मामायुधानि च कामेश्वर्यादिकाः पान्तु त्रिकोणे कोणसंस्थिताः विन्दुचक्रे तथा पातु श्रीमत्त्रिपुरसुन्दरी। इदं श्रीकवचं नित्यं त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिमवाप्नोति सर्वाभीष्टफलप्रदं। श्रीत्रिपुरसुन्दरी देव्यार्पणमस्तु।